पूर्वापरात्रिसञ्चार चराचर विकासका। उत्तिष्ठ लोककल्याण सूर्यनारायण प्रभो। सप्तास्वरस्मिरधसन्ततलोकचार श्रीद्वादशात्मकमनीय त्रिमूर्तिरूपा। सन्ध्यात्रयार्चित वरेण्य दिवाकरेश श्रीसूर्यदेव भगवन् कुरु सुप्रभातम्। अज्ञानगाढतमसः पटलं विदार्य ज्ञानातपेन परिपोषयसीह लोकम्। आरोग्यभाग्यमपि सम्प्रददासि भानो श्रीसूर्यदेव भगवन् कुरु सुप्रभातम्। छायापते सकलमानवकर्मसाक्षिन् सिंहाक्षरास्यधिपपापविनाशकारिन् पीडोपशान्तिकरपावनका।